सवेसिं पढमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूजायाणं नमो लोये सवसाहुणं येसु पञ्चनमुकारो सवपावपणासनो मङ्गलाणं च सवेसिं पढमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूजायाणं नमो लोये सवसाहुणं येसु पञ्चनमुकारो सवपावपणासनो मङ्गलाणं च सवेसिं पढमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूजायाणं नमो लोये सवसाहुणं येसु पञ्चनमुकारो सवपावपणासनो मङ्गलाणं च सवेसिं पढमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूजायाणं नमो लोये सवसाहुणं येसु पञ्चनमुकारो सवपावपणासनो मङ्गलाणं च सवेसिं पढमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूजायाणं नमो लोये सवसाहुणं येसु पञ्चनमुकारो सवपावपणासनो मङ्गलाणं च सवेसिं पढमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूजायाणं नमो लोये सवसाहुणं येसु पञ्चनमुकारो सवपावपणासनो मङ्गलाणं च सवेसिं पढमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूजायाणं नमो लोये सवसाहुणं येसु पञ्चनमुकारो सवपावपणासनो मङ्गलाणं च सवेसिं पढमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूजायाणं नमो लोये सवसाहुणं येसु पञ्चनमुकारो सवपावपणासनो मङ्गलाणं च सवेसिं पढमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूजायाणं नमो लोये सवसाहुणं येसु पञ्च
पंचणमुकारो सर्वपावपनाशनो मङ्गलाणं च सवेसिं पठमं हवै मङ्गलम्। नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूज्यायाणं नमो लोये सवसाहुणं। येषु पंचणमुकारो सर्वपावपनाशनो मङ्गलाणं च सवेसिं पठमं हवै मङ्गलम्। नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूज्यायाणं नमो लोये सवसाहुणं। येषु पंचणमुकारो सर्वपावपनाशनो मङ्गलाणं च सवेसिं पठमं हवै मङ्गलम्। नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूज्यायाणं नमो लोये सवसाहुणं। येषु पंचणमुकारो सर्वपावपनाशनो मङ्गलाणं च सवेसिं पठमं हवै मङ्गलम्। नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूज्यायाणं नमो लोये सवसाहुणं। येषु पंचणमुकारो सर्वपावपनाशनो मङ्गलाणं च सवेसिं पठमं हवै मङ्गलम्। नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूज्यायाणं नमो लोये सवसाहुणं। येषु पंचणमुकारो सर्वपावपनाशनो मङ्गलाणं च सवेसिं पठमं हवै मङ्गलम्। नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूज्यायाणं नमो लोये सवसाहुणं। येषु पंचणमुकारो सर्वपावपनाशनो मङ्गलाणं च सवेसिं पठमं हवै मङ्गलम्। नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूज्यायाणं नमो लोये सवसाहुणं। येषु पंचणमुकारो सर्वपावपनाशनो मङ्गलाणं च सवेसिं पठमं हवै मङ्गलम्। नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूज्यायाणं नमो लोये सवसाहुणं। येषु पंचणमुकारो सर्वपावपनाशनो मङ्गलाणं च सवेसिं पठमं हवै मङ्गलम्। नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूज्यायाणं नमो
च सवेसिं पढमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूजायाणं नमो लोये सवसाहुणं येसु पञ्चनमुकारो सवपावपनासनो मङ्गलाणं च सवेसिं पढमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूजायाणं नमो लोये सवसाहुणं येसु पञ्चनमुकारो सवपावपनासनो मङ्गलाणं च सवेसिं पढमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूजायाणं नमो लोये सवसाहुणं येसु पञ्चनमुकारो सवपावपनासनो मङ्गलाणं च सवेसिं पढमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूजायाणं नमो लोये सवसाहुणं येसु पञ्चनमुकारो सवपावपनासनो मङ्गलाणं च सवेसिं पढमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूजायाणं नमो लोये सवसाहुणं येसु पञ्चनमुकारो सवपावपनासनो मङ्गलाणं च सवेसिं पढमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूजायाणं नमो लोये सवसाहुणं येसु पञ्चनमुकारो सवपावपनासनो मङ्गलाणं च सवेसिं पढमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूजायाणं नमो लोये सवसाहुणं येसु पञ्चनमुकारो सवपावपनासनो मङ्गलाणं च सवेसिं पढमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूजायाणं नमो लोये सवसाहुणं येसु पञ्चनमुकारो सवपावपनासनो मङ्गलाणं च सवेसिं पढमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूजायाणं नमो लोये सवसाहुणं येसु पञ्चन
पंचनमोकारो सर्वपावपनाशनो मङ्गलाणं च सवेसिं पठमं हवै मङ्गलम्। नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूज्यायाणं नमो लोये सवसाहुणं। एषो पंचनमोकारो सर्वपावपनाशनो मङ्गलाणं च सवेसिं पठमं हवै मङ्गलम्। नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूज्यायाणं नमो लोये सवसाहुणं। एषो पंचनमोकारो सर्वपावपनाशनो मङ्गलाणं च सवेसिं पठमं हवै मङ्गलम्। नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूज्यायाणं नमो लोये सवसाहुणं। एषो पंचनमोकारो सर्वपावपनाशनो मङ्गलाणं च सवेसिं पठमं हवै मङ्गलम्। नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूज्यायाणं नमो लोये सवसाहुणं। एषो पंचनमोकारो सर्वपावपनाशनो मङ्गलाणं च सवेसिं पठमं हवै मङ्गलम्। नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूज्यायाणं नमो लोये सवसाहुणं। एषो पंचनमोकारो सर्वपावपनाशनो मङ्गलाणं च सवेसिं पठमं हवै मङ्गलम्। नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूज्यायाणं नमो लोये सवसाहुणं। एषो पंचनमोकारो सर्वपावपनाशनो मङ्गलाणं च सवेसिं पठमं हवै मङ्गलम्। नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूज्यायाणं नमो लोये सवसाहुणं। एषो पंचनमोकारो सर्वपावपनाशनो मङ्गलाणं च सवेसिं पठमं हवै मङ्गलम्। नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूज्यायाणं नमो लोये सवसाहुणं। एषो पंचनमोकारो सर्वपावपनाशनो मङ्गलाणं च सवेसिं पठमं हवै मङ्गलम्। नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूज्यायाणं नमो
पंचनमुकारो सर्वपावपनाशनो मङ्गलाणं च सवेसिं पठमं हवै मङ्गलम्। नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूज्यायाणं नमो लोये सवसाहुणं। येषु पंचनमुकारो सर्वपावपनाशनो मङ्गलाणं च सवेसिं पठमं हवै मङ्गलम्। नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूज्यायाणं नमो लोये सवसाहुणं। येषु पंचनमुकारो सर्वपावपनाशनो मङ्गलाणं च सवेसिं पठमं हवै मङ्गलम्। नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूज्यायाणं नमो लोये सवसाहुणं। येषु पंचनमुकारो सर्वपावपनाशनो मङ्गलाणं च सवेसिं पठमं हवै मङ्गलम्। नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूज्यायाणं नमो लोये सवसाहुणं। येषु पंचनमुकारो सर्वपावपनाशनो मङ्गलाणं च सवेसिं पठमं हवै मङ्गलम्। नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूज्यायाणं नमो लोये सवसाहुणं। येषु पंचनमुकारो सर्वपावपनाशनो मङ्गलाणं च सवेसिं पठमं हवै मङ्गलम्। नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूज्यायाणं नमो लोये सवसाहुणं। येषु पंचनमुकारो सर्वपावपनाशनो मङ्गलाणं च सवेसिं पठमं हवै मङ्गलम्। नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूज्यायाणं नमो लोये सवसाहुणं। येषु पंचनमुकारो सर्वपावपनाशनो मङ्गलाणं च सवेसिं पठमं हवै मङ्गलम्। नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूज्यायाणं नमो लोये सवसाहुणं। येषु पंचनमुकारो सर्वपावपनाशनो मङ्गलाणं च सवेसिं पठमं हवै मङ्गलम्।
पवनपनासनु मङ्गलाणं च सवेसिं पठमं हवै मङ्गलम्। नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूज्यायाणं नमो लोये सवसाहुणं। येसु पञ्चनमुकारो सवपावपनासनो मङ्गलाणं च सवेसिं पठमं हवै मङ्गलम्। नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूज्यायाणं नमो लोये सवसाहुणं। येसु पञ्चनमुकारो सवपावपनासनो मङ्गलाणं च सवेसिं पठमं हवै मङ्गलम्। नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूज्यायाणं नमो लोये सवसाहुणं। येसु पञ्चनमुकारो सवपावपनासनो मङ्गलाणं च सवेसिं पठमं हवै मङ्गलम्। नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूज्यायाणं नमो लोये सवसाहुणं। येसु पञ्चनमुकारो सवपावपनासनो मङ्गलाणं च सवेसिं पठमं हवै मङ्गलम्। नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूज्यायाणं नमो लोये सवसाहुणं। येसु पञ्चनमुकारो सवपावपनासनो मङ्गलाणं च सवेसिं पठमं हवै मङ्गलम्। नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूज्यायाणं नमो लोये सवसाहुणं। येसु पञ्चनमुकारो सवपावपनासनो मङ्गलाणं च सवेसिं पठमं हवै मङ्गलम्। नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूज्यायाणं नमो लोये सवसाहुणं। येसु पञ्चनमुकारो सवपावपनासनो मङ्गलाणं च सवेसिं पठमं हवै मङ्गलम्। नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूज्यायाणं नमो लोये सवसाहुणं। येसु पञ्चनमुकारो सवपावपनासनो मङ्गलाणं च सवेसिं पठमं हवै मङ्गलम्। नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूज्यायाणं नमो लोये सवसाहुणं।
पवनपनासनो मङ्गलाणं च सवेसिं पठमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूज्यायाणं नमो लोये सवसाहुणं येसु पञ्चनमुकारो सवपावपनासनो मङ्गलाणं च सवेसिं पठमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूज्यायाणं नमो लोये सवसाहुणं येसु पञ्चनमुकारो सवपावपनासनो मङ्गलाणं च सवेसिं पठमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूज्यायाणं नमो लोये सवसाहुणं येसु पञ्चनमुकारो सवपावपनासनो मङ्गलाणं च सवेसिं पठमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूज्यायाणं नमो लोये सवसाहुणं येसु पञ्चनमुकारो सवपावपनासनो मङ्गलाणं च सवेसिं पठमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूज्यायाणं नमो लोये सवसाहुणं येसु पञ्चनमुकारो सवपावपनासनो मङ्गलाणं च सवेसिं पठमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूज्यायाणं नमो लोये सवसाहुणं येसु पञ्चनमुकारो सवपावपनासनो मङ्गलाणं च सवेसिं पठमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूज्यायाणं नमो लोये सवसाहुणं येसु पञ्चनमुकारो सवपावपनासनो मङ्गलाणं च सवेसिं पठमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूज्यायाणं नमो लोये सवसाहुणं येसु पञ्चनमुकारो सवपावपनासनो मङ्गलाणं च सवेसिं पठमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूज्यायाणं नमो लोये सवसाहुणं
येषु पञ्चनमुकारो सर्वपापनाशनो मङ्गलाणं च सवेसिं पठमं हवै मङ्गलम्। नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूज्यायाणं नमो लोये सवसाहुणं। येषु पञ्चनमुकारो सर्वपापनाशनो मङ्गलाणं च सवेसिं पठमं हवै मङ्गलम्। नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूज्यायाणं नमो लोये सवसाहुणं। येषु पञ्चनमुकारो सर्वपापनाशनो मङ्गलाणं च सवेसिं पठमं हवै मङ्गलम्। नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूज्यायाणं नमो लोये सवसाहुणं। येषु पञ्चनमुकारो सर्वपापनाशनो मङ्गलाणं च सवेसिं पठमं हवै मङ्गलम्। नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूज्यायाणं नमो लोये सवसाहुणं। येषु पञ्चनमुकारो सर्वपापनाशनो मङ्गलाणं च सवेसिं पठमं हवै मङ्गलम्। नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूज्यायाणं नमो लोये सवसाहुणं। येषु पञ्चनमुकारो सर्वपापनाशनो मङ्गलाणं च सवेसिं पठमं हवै मङ्गलम्। नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूज्यायाणं नमो लोये सवसाहुणं। येषु पञ्चनमुकारो सर्वपापनाशनो मङ्गलाणं च सवेसिं पठमं हवै मङ्गलम्। नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूज्यायाणं नमो लोये सवसाहुणं। येषु पञ्चनमुकारो सर्वपापनाशनो मङ्गलाणं च सवेसिं पठमं हवै मङ्गलम्। नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूज्यायाणं नमो लोये सवसाहुणं। येषु पञ्चनमुकारो सर्वपापनाशनो मङ्गलाणं च सवेसिं पठमं हवै मङ्गलम्। नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूज्यायाणं
सवेसिं पठमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूज्यायाणं नमो लोये सवसाहुणं येसु पञ्चनमुकारो सवपावपनासनो मङ्गलाणं च सवेसिं पठमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूज्यायाणं नमो लोये सवसाहुणं येसु पञ्चनमुकारो सवपावपनासनो मङ्गलाणं च सवेसिं पठमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूज्यायाणं नमो लोये सवसाहुणं येसु पञ्चनमुकारो सवपावपनासनो मङ्गलाणं च सवेसिं पठमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूज्यायाणं नमो लोये सवसाहुणं येसु पञ्चनमुकारो सवपावपनासनो मङ्गलाणं च सवेसिं पठमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूज्यायाणं नमो लोये सवसाहुणं येसु पञ्चनमुकारो सवपावपनासनो मङ्गलाणं च सवेसिं पठमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूज्यायाणं नमो लोये सवसाहुणं येसु पञ्चनमुकारो सवपावपनासनो मङ्गलाणं च सवेसिं पठमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूज्यायाणं नमो लोये सवसाहुणं येसु पञ्चनमुकारो सवपावपनासनो मङ्गलाणं च सवेसिं पठमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूज्यायाणं नमो लोये सवसाहुणं येसु पञ्चनमुकारो सवपावपनासनो मङ्गलाणं च सवेसिं पठमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूज्यायाणं नमो लोये सवसाहुणं येसु
पंचणमुकारो सव पावपनासनो मंगलाणं च सवेसिं पठमं हवै मंगलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूज्यायाणं नमो लोये सवसाहुणं येसु पंचणमुकारो सव पावपनासनो मंगलाणं च सवेसिं पठमं हवै मंगलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूज्यायाणं नमो लोये सवसाहुणं येसु पंचणमुकारो सव पावपनासनो मंगलाणं च सवेसिं पठमं हवै मंगलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूज्यायाणं नमो लोये सवसाहुणं येसु पंचणमुकारो सव पावपनासनो मंगलाणं च सवेसिं पठमं हवै मंगलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूज्यायाणं नमो लोये सवसाहुणं येसु पंचणमुकारो सव पावपनासनो मंगलाणं च सवेसिं पठमं हवै मंगलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूज्यायाणं नमो लोये सवसाहुणं येसु पंचणमुकारो सव पावपनासनो मंगलाणं च सवेसिं पठमं हवै मंगलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूज्यायाणं नमो लोये सवसाहुणं येसु पंचणमुकारो सव पावपनासनो मंगलाणं च सवेसिं पठमं हवै मंगलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूज्यायाणं नमो लोये सवसाहुणं येसु पंचणमुकारो सव पावपनासनो मंगलाणं च सवेसिं पठमं हवै मंगलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूज्यायाणं नमो लोये सवसाहुणं येसु पंचणमुकारो सव पावपनासनो मंगलाणं च सवेसिं पठमं हवै मंगलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूज्यायाणं नमो
पवनपनासनो मङ्गलाणं च सवेसिं पढमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूजायाणं नमो लोये सवसाहुणं येसु पञ्चनमुकारो सवपावपनासनो मङ्गलाणं च सवेसिं पढमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूजायाणं नमो लोये सवसाहुणं येसु पञ्चनमुकारो सवपावपनासनो मङ्गलाणं च सवेसिं पढमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूजायाणं नमो लोये सवसाहुणं येसु पञ्चनमुकारो सवपावपनासनो मङ्गलाणं च सवेसिं पढमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूजायाणं नमो लोये सवसाहुणं येसु पञ्चनमुकारो सवपावपनासनो मङ्गलाणं च सवेसिं पढमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूजायाणं नमो लोये सवसाहुणं येसु पञ्चनमुकारो सवपावपनासनो मङ्गलाणं च सवेसिं पढमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूजायाणं नमो लोये सवसाहुणं येसु पञ्चनमुकारो सवपावपनासनो मङ्गलाणं च सवेसिं पढमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूजायाणं नमो लोये सवसाहुणं येसु पञ्चनमुकारो सवपावपनासनो मङ्गलाणं च सवेसिं पढमं हवै मङ्गलम् नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो पूजायाणं नमो लोये सवसाहुणं येसु पञ्चनमुकारो सवपावपनासनो मङ्गलाणं च